महाभारत के अनुसार मधुसूदन भगवान श्री कृष्ण जी का ही एक प्रसिद्ध नाम है। मधु नामक दैत्य का वध करने के कारण श्री कृष्ण जी का नाम मधुसूदन है। विष्णु सहस्त्रनाम दुस्वप्ने स्मरण गोविंदम संकटे मधुसूदनम के अनुसार किसी भी प्रकार के संकट में श्री विष्णु जी के नाम मधुसूदन का स्मरण करना चाहिए। मधुसूदन स्तोत्र के रचयिता श्री वेद व्यास जी के पुत्र शुकदेव जी हैं। शुकदेव जी ने ही परीक्षित को श्रीमद्भागवत सुनाई थी। मधुसूदन स्तोत्र में शुकदेव जी ने 12 अक्षर महामंत्र ओम नमो भगवते वासुदेवाय की महिमा का भी वर्णन किया है। श्री गणेशाय नमः। ओमिति ज्ञानमात्रेण रोगजीर्णेन निर्जिताः कालनिद्रां प्रपन्नोऽस्मि त्राहि मां मधुसूदन। न गतिर्विद्यते चान्या त्वमेव शरणं मम। पापापङ्गे निमग्नोऽस्मि त्राहि मां मधुसूदन। मोहितो मोहजालेन पुत्रधार गृहादिषु तृष्णया पीडयमानोऽस्मि त्राहि मां मधुसूदन। भक्तिहीनं च दीनं च दुःखशोकातुरं प्रभो अनाश्रयमनारथं च त्राहि मां मधुसूदन। गतागतेन शान्तोऽस्मि दीर्घसंसारवतर्मसु येन भूयो न गच्छामि त्राहि मां मधुसूदन। बहवो हि मया दृष्टा कलेशश्चैव पृथक् पृथक् गर्भवासे महद्दुःखं त्राहि मां मधुसूदन। तेन देव प्रपन्नोऽस्मि त्राणार्थं त्वत्परायणः दुःखार्णव परित्राणात् त्राहि मां मधुसूदन। वाचा यच्च प्रतिज्ञातं कर्मणा नोपपादितं तत्पापार्जितमग्नोऽस्मि त्राहि मां मधुसूदन। सुकृतं न कृतं किञ्चित् दुष्कृतं च कृतं मया घोरे भवे निमग्नोऽस्मि त्राहि मां मधुसूदन। देहान्तरसहस्रेषु चान्योऽन्यं भ्रामितो हयं तिर्यक्त्वं मानुषस्त्वं च त्राहि मां मधुसूदन। वाचयामि यथोन्मत्तः प्रलपामि तवाग्रतः जरामरणभीतोऽस्मि त्राहि मां मधुसूदन। यत्र यत्र च यातोऽस्मि स्त्रीषु वा पुरुषेषु वा तत्र तत्राचला भक्तिस्त्राहि मां मधुसूदन। गत्वा गत्वा निवर्तन्ते चन्द्रसूर्याधयो ग्रहाः कदापि न निवर्तन्ते द्वादशाक्षरचिन्तकाः। ऊर्ध्वपातालमर्त्येषु व्याप्तलोकजगत्त्रयम्। द्वादशाक्षरात् परं नास्ति वासुदेवेन भाषितम्। द्वादशाक्षरं महामन्त्रं सर्वकामफलप्रदम्। गर्भवासनिवासेन शुकेन परिभाषितम्। द्वादशाक्षरं निराहारो यः पठेत् हरिवासरे स गच्छेद वैष्णवं स्थानं यत्र योगेश्वरो हरिः। इति श्रीशुकदेव विरचितं मधुसूदनस्तोत्रम्।